ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धेनामावित्र्यावतु गुरुब्रह्मा गुरुर्विष्णुर्गुरुदेवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। वागीसाद्याः सुमनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। शारदा शारदाम्भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिं क्रियात्। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं। गोष्पदीकृतवारासिं मसकीकृतराक्षसं रामायण महामाला रत्नं वन्दे नीलात्मजम्। अञ्जनानन्दनं वीरं जानकी शोकनाशनं कपीसम् अक्षहन्तारं वन्दे लङ्काभयङ्करम्। आमिषीकृतमार्ताण्डं गोष्पदीकृतसागरं तृणीकृतदशग्रीवम् आञ्जनेयं नमाम्यहं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। उल्लङ्घ्य सिन्धोः सलिलं सलीलं यशोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। श्रीराघवं दशरथात्मजमप्रमेयं सीतापतिं रघुकुलान्वयरत्नदीपम् आजानुबाहुं अरविन्ददलायताक्षं रामं निशाचरविनाशकरं नमामि। वैदेही सहितं सुरद्रमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम्। अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं भरतादिभिः परिवृतं रामं भजे श्यामलं। वामे भूमिसुता पुरश्च हनुमान् पश्चात् सुमित्रासुतः शत्रुघ्नो भरतश्च पार्श्वदलयोः वायव्यादिकोणेषु च सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जाम्बवान्। मध्ये नीलसरोजकोमलरुचिं रामं भजे श्यामलं। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनं च प्रणमामि पुनः पुनः। ओं श्री सीतारामाभ्यां नमः। श्री गुरुभ्यो नमः। हरिः ओं। भूय एव महातेजा हनुमान् मारुतात्मजः अब्रवीत् प्रसृतं वाक्यं सीता प्रत्ययकारणात्। वानरोऽहं महाभागे दूतो रामस्य धीमतः रामनामाङ्कितं छेदं पश्य देव्यङ्गुलीयकं। प्रत्ययार्धं तवानीतं तेन दत्तं महात्मना समास्वसिः भद्रन्ते क्षेन दुःखपलाह्यसि इत्युक्त्वा प्रददौ तस्यै सीतायै वानरोत्तमः। गृहीत्वा प्रेक्षमाना सा भर्तुः करविभूषणं भर्तारमिव सम्प्राप्ता जानकी मुदिताभवत्। चारु तद्वदनं तस्याः ताम्रशुक्लायते क्षणम् अशोभत विशालाक्षा राहुमुक्त इवोडुराट्। ततः सा ह्रीमती बाला भर्तृसन्देशहर्षिता परितुष्टा प्रियं कृत्वा प्रशंस महाकपिम्। विक्रान्तस्त्वं समर्थस्त्वं प्राज्ञस्त्वं वानरोत्तम येनेदं राक्षसपदं त्वयैकेन प्रदर्शितम्। शतयोजनविस्तीर्णः सागरो मकरालयः विक्रमश्लाघनीयेन क्रमता गोष्पदीकृतः। न हि त्वां प्राकृतं मन्ये वानरं वानरर्षभा
यस्य ते नास्ति सन्त्रासो रावणान्नापि सम्भ्रमः अर्हसे च कपिश्रेष्ठा मया सभिभाषितुम् यद्यसि प्रेषितस्तेन रामेण विदितात्मना प्रेषयिष्यति दुर्दर्शो रामो न ह्यपरीक्षितम् पराक्रममविज्ञाय मत्सकासं विशेषतः दिष्ट्या स कुशली रामो धर्मात्मा सत्यसङ्गरः लक्ष्मणश्च महातेजः सुमित्रानन्दवर्धनः कुशली यदि काकुत्स्थः किन्न सागरमेखलाम् महीं दहति कोपेन युगान्ताग्निर्वोत्थितः अथवा शक्तिमन्तौ तौ सुराणामपि निग्रहे ममैव तु न दुःखानाम् अस्ति मन्ये विपर्ययः कश्चिन्न व्यथितो रामः कच्छिन्न परितप्यते उत्तराणि च कार्याणि कुरुते पुरुषोत्तमः कच्चिन्नति न सम्भ्रातः कार्येषु च न मुह्यति कच्चित् पुरुषकार्याणि कुरुते नृपतेः सुतः द्विविधं त्रिविधोपायम् उपायमपि सेवते विजिगीषुः सुहृत् कच्चित् मित्रेषु च परन्तपः कच्चिन्मित्राणि लभते मित्रैश्चाप्यभिगम्यते कच्चित् कल्याणमित्रश्च मित्रैश्चापि पुरस्कृतः कश्चिदाशास्ति देवानां प्रसादं पार्थिवात्मजः कच्चित् पुरुषकारं च दैवं च प्रतिपद्यते कच्चिन्न विगतः स्नेहः प्रवासान्मयि राघवः कच्चिन्मां व्यसनादस्मात् मोक्षयिष्यति वानर सुखानामुचितो नित्यम् असुखानामनौचितः दुःखमुत्तरमासाद्य कच्चिद्रामो न सीदसि कौसल्यायास्तदा कश्चित् सुमित्रायास्तथैव च अभीक्ष्णं श्रूयते कच्चित् कुशलं भरतस्य च मन्निमित्तेन मानार्हः कच्चिच्चोकेन राघवः कच्चिन्नान्यमना रामः कच्चिन्मां तारयिष्यति कच्चिदक्षोहिणीं भीमां भरतो भ्रातृवत्सलः ध्वजिनीं मन्त्रिभिर्गुप्तां प्रेषयिष्यति मत्कृते वानराधिपतिः श्रीमान् सुग्रीवः कच्चिदेष्यति मत्कृते हरिभिर्वीरैः वृतो दन्तनखायुधैः कच्चिच्च लक्ष्मणः सूरः सुमित्रानन्दवर्धनः अस्त्रविच्चरणजालेन राक्षसान् विधमिष्यति रौद्रेण कच्चिदस्त्रेण ज्वलता निहतं रणे द्रक्ष्याम्यल्पेन कालेन रावणं ससुहृज्जनं कच्चिन्न तद्देम समानवर्णं दस्याननं पद्मसमानगन्धी यया विना शुष्यति शोकदीनं जलक्षये पद्ममिवातपेन धर्मापदेशात्यजश्च राज्यं मां चाप्यर्यनं नयतः पदादितम् नासीद्यथा यन्न यस्य न भीर्न शोकः कश्चित् सधैर्यं हृदये करोति न चास्य माता न पिता न चान्यः स्नेहाद्विशिष्टोऽस्ति मया समो वा तावत्त्वहं दूत जिजीविषेयं यावत् प्रवृत्तिं शृणुयां प्रियस्य इतीव देवी वचनं महार्दं तं वानरेन्द्रं मधुरार्धमुक्त्वा श्रोतुं पुनस्तस्य वचोभिरामं रामार्धयुक्तं विरराम राम सीताया वचनं श्रुत्वा मारुतिभिर्भीमविक्रमः शिरस्यञ्जलिमादाय वाक्यमुत्तरमब्रवीत् नत्वामि हस्तां जानीते रामः कमललोचने तेन त्वां नानयत्यासु सचीमिव पुरन्दरः श्रुत्वैव तु वचो मह्यं क्षिप्रमेष्यति राघवः चमूं प्रकर्षन् महतीं हर्व्युक्ष गणसङ्कुलां विष्टम्भयित्वा बाणोगैः अक्षोभ्यं वरुणालयं करिष्यति पुरीं लङ्कां काकुत्स्थः शान्तराक्षसां तत्र यद्यन्तरा मृत्युः यदि देवाः सहासुराः स्थास्यन्ति पदि रामस्य सतानपि वधिष्यति तव दर्शनजेरा नार्ये शोकेन परिपूरितः
न शर्म लभते रामः सिंहाद्दित इव द्विपः मलयेन च विन्ध्येन मेरुणा मन्दरेण च दर्दुरेण च ते देवी शपे मूलफलेन च यथा सुनयनं वल्गु बिम्बोष्टं चारुकुण्डलं मुखं द्रक्ष्यसि रामस्य पूर्णचन्द्रमिवोदितं क्षिप्रं द्रक्ष्यसि वैदेही रामं प्रस्रवणे गिरौ शतकर्तुमिवासीनं नागराजस्य मूर्धनि न मांसं राघवो भुङ्क्ते न चापि मधुसेवते वन्यं सुविहितं नित्यं भक्तमश्नाति पञ्चमं नैव दंशान्नमसकान् न कीटान् न सरीसृपान् राघवो पनयेद्ग्रात्रात् त्वद्गतेनान्तरात्मना नित्यं ध्यानपरो रामो नित्यं शोकपरायणः नान्यच्चिन्तयते किञ्चित् स तु कामवशं गतः अनिद्रः सततं रामः सुप्तोऽपि च नरोत्तमः सीतेति मधुरां वाणीं व्याहरन् प्रतिबुध्यते दृष्ट्वा फलं वा पुष्पं वा यद्वान्यं सुमनोहरं बहुशोः प्रियेत्येवं स्वं संस्त्वामभिभाषते सदेवि नित्यं परितप्यमानः त्वामेव सीतेत्यभिभाषमानः धृतव्रतो राजसुतो महात्मा तवैव लाभाय कृतप्रयत्नः सा रामसङ्कीर्तनवीतशोका रामस्य शोकेन समानशोका शरन्मुखे शाम्बुदशेषचन्द्राणि सेव वैदेहसुता बभूव इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 36 सर्गः एतत्तलं रामचन्द्रार्पणमस्तु। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतुपर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पौत्रिणः अधनाः सदनाः सन्तु जीवन्तु शरदां शतं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं प्रोक्तं महापातकनाशनं शृण्वन् रामायणं भक्त्या यः पादं पदमेव वा स जाति ब्रह्मणस्थानं ब्रह्मणा पूज्यते सदा। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दीवरस्यामो हृदयस्थो जनार्दनः। मङ्गलं कौसलेन्द्राय महनीयगुणाब्धये चक्रवर्तितनूजाय सार्वभौमाय मङ्गलम्। अमृतोत्पादने दैत्यान् घ्नतो वज्रधरस्य यत् अदितिर्मङ्गलं प्रादात् तत्ते भवन्तु मङ्गलम्। त्रीन् विक्रमान् प्रक्रमतो विष्णोरमद तेजसः यदासीन्मङ्गलं राम तत्ते भवतु मङ्गलम्। ऋतवः सागराद्वीपा वेदालोकादिशश्च ते मङ्गलानि महाबाहो दिशन्तु तव सर्वदा। वेदान्तवेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलम्। विश्वामित्रान्तरङ्गाय मिथिलानगरीपतेः भाग्यानां परिपाकाय भव्यरूपाय मङ्गलम्। पितृभक्ताय सततं भ्रातृभिः सह सीतया नन्दिताखिललोकाय रामभद्राय मङ्गलम्। त्यक्तसाकेतवासाय चित्रकूटविहारिणे सेव्याय सर्वयमिनां धीरोदाराय मङ्गलम्। सौमित्रिणा च जानक्या चापबाणासिधारिणे संसेव्याय सदा भक्त्या स्वामिने मम मङ्गलम्। दण्डकारण्यवासाय खण्डितामरशत्रवे गृध्रराजाय भक्ताय मुक्तिदायास्तु मङ्गलम्। सादरं शबरीदत्तफलमूलाभिलाषिने सौलभ्य परिपूर्णाय सत्त्वोद्रिक्ताय मङ्गलम्। हनुमत्समवेताय हरीशाभीष्टदायिने वालिप्रमथनायास्तु महाधीराय मङ्गलम्। श्रीमते रघुवीराय सेतुल्लङ्घितसिन्धवे
जितराक्षसराजाय रणधीराय मङ्गलम् विभीषणकृते प्रीत्या लङ्काभीष्टप्रदायिने सर्वलोकशरण्याय रामभद्राय मङ्गलम् ब्रह्मादिदेवसेव्याय ब्रह्मण्याय महात्मने जानकी प्राणनाथाय रघुनाथाय मङ्गलम् यन्मङ्गलं सहस्राक्षे सर्वदेव नमस्कृते वृत्रनाशे समभवत्तत्ते भवतु मङ्गलम् यन्मङ्गलं सुवर्ण्यस्य विनता कल्पयत्पुरा अमृतं प्रार्थयानस्य तत्ते भवतु मङ्गलम् आसाद्य नगरीं दिव्यामभिषिक्ताय सीतया राजाधिराजराजाय रामभद्राय मङ्गलम् मङ्गलाशासनपरैः मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम् कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। सर्वे जना सुखिनो भवन्तु। మన ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. హరి ఓం.